हाँ करो। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् आत्मानं संस्कृतस्य सदा भक्तौ वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। अस्तु, वयम् इदानीम् अद्यतनवर्गस्य आरम्भं कुर्मः। अत्र एवमस्ति, गतदिवसे अस्माकम् एका कथा समाप्ता, सिंहशशककथा। सा कथा समाप्ता। सन्दर्भः अस्ति सिंहः पिङ्गळकः। पिङ्गळकात् पिङ्गळकस्य व्यवहारेण दुःखितौ कर्डकदमनकौ पिङ्गळकस्य तथा सञ्जीवक इति वृषभस्य च मैत्रीं विश्लेषयितुं दमनकस्य चिन्तनं चलति। तस्मिन् सन्दर्भे कर्डकदमनकयोः सम्भाषणं चलति। तत्र कथञ्चित् एतयोः द्वयोः मैत्री विश्लेषणीया, विघटनीया इति प्रतिश्रुतः अस्ति दमनकः। कर्डकस्य तावान् विश्वासः नास्ति। सः किञ्चित् भयम् अनुभवति, एतादृश सामर्थ्यं दमनके अस्ति वा न वा इति। परन्तु दमनकः भिन्नैः भिन्नैः उदाहरणैः कथाभिः कर्डकं तत्र दृढं कर्तुं प्रयत्नं करोति। तदाधारेण यदा सः उक्तवान् अन्तिमा कथा, यदि वा बुद्धिमान् दुर्बलः चेदपि सबलं मारयितुं शक्नोति इति। यः बुद्धिमान् अस्ति, बुद्धिप्रधानमस्ति, न तु बलं केवलं। तर्हि बलवतः सिंहस्य मारणं दुर्बलेन शशेन कथं कृतमिति गतकथायां वयं दृष्टवन्तः। तदनन्तरम् इदानीम् अग्रिमः इदानीं द्वयोः पुनः मूलकथां प्रति आगच्छामः। अर्थात् इदानीं तस्य बुद्धिर्बलं यस्य इति अभवत्, तावत्पर्यन्तं वयम् इदानीम् अन्तिमवर्गे वयं कृतवन्तः। इदानीम् कथायाः अग्रिमभागं प्रति वयं गच्छामः। तत्र एवमस्ति, तद्यदि भवान् कथयति तत् तत्रैव गत्वा तयोः स्वबुद्धिप्रभावेण मैत्रीभेदं करोमि इति कः वदति? दमनकः वदति। तद्यदि भवान् कथयति, अर्थात् भवान् यदि वदति, अरे नहीं तो बोल भी सकते हैं। एकनिमेषः महोदय, किञ्चित् मधुकर किञ्चित् तद् निष्कासयतु। एतद् अस्तु, अहं कृतवान्। तर्हि सः वदति, इति भवान् कथयति तत् तत्रैव गत्वा किं करोमि? अहं तत्र गत्वा तस्य हननं करिष्यामि, अथवा तं हननं न, तस्य किञ्चित् उपायं पश्यामि इति। तत्रैव गत्वा तयोः
स्वबुद्धिप्रभावेण मैत्रीभेदं करोमि इति। तद्यदि भवान् कथयति तत्रैव गत्वा कयोः तयोः पिङ्गलक सञ्जीवकयोः बुद्धिप्रभावेण मैत्रीभेदं करिष्यामि इति। तयोः द्वयोः मध्ये या मैत्री अस्ति तद् अहं मैत्रीभेदं करोमि इति। इदानीं कर्णकः एतस्य भिन्नभिन्नकथाः श्रुत्वा इदानीं किञ्चित् इदानीं तस्य धैर्यम् आगतं। सः वदति, कर्णकः वदति, किं वदति? भद्र, यद्येवं तर्हि गच्छ, शिवास्ते पन्थानः सन्तु, यथा अभिप्रेतम् अनुष्ठीयताम् इति वदति। अर्थात् इदानीं यदि भवान् चिन्तयति एवं भवितुम् अर्हति, यद्येवं तर्हि गच्छ, भवान् गच्छतु, शिवास्ते पन्थानः सन्तु, भवतः मार्गे शुभं भवतु, यथा अभिप्रेतम् अनुष्ठीयताम्। अर्थात् भवतः यदा बुद्धौ भवति, यदा किञ्चित् यदा भवान् यदा इच्छति यदा तथा करोतु भवान् इदानीम् इति उक्तवान्। दमनकः तत्र यदा अथ दमनकः इदानीम् अत्र आगतमस्ति, अथ दमनकः सञ्जीवकवियुक्तं पिङ्गलकम् अवलोक्य तत्रान्तरे प्रणम्य अग्रे समुपविष्टः। इदानीम् एतत् कर्तुं यदा गच्छति विश्लेषणं विघटनं, तर्हि द्वयोः यदा युगपद् भवति तौ द्वौ तत्र कर्तुं न शक्यते। सः अवसरं दृष्टवान्। इदानीं दमनकः किं दृष्टवान्? तम् अवलोकितवान्। कीदृशं? सञ्जीवकवियुक्तं पिङ्गलकम् अवलोक्य। अर्थात् इदानीं सञ्जीवकः तेन सह नास्ति, एकाकी अस्ति दमनकः, सिंहः। तर्हि तत् समयं दृष्ट्वा तत्रान्तरे प्रणम्य अग्रे समुपविष्टः, तस्य समीपं पुरतः गतवान्। अर्थात् इदानीं किञ्चित् यदा पिङ्गलकं दृष्ट्वा तस्य समीपं गत्वा नमस्कृत्य पुरतः उपविष्टः। कस्य पुरतः? सिंहस्य पुरतः। तथा तं दृष्ट्वा पिङ्गलकोऽपि तमाह। तं दृष्ट्वा पिङ्गलकः वदति तं, भद्र, किं चिरात् दृष्टः? भवान् एतावत् कालं कुत्र आसीत्? बहुदिनानि जातानि भवन्तं मेलित्वा यदा इति सः उक्तवान्। बहुदिनानि जातानि भद्र, किं बहुकालानन्तरं दृष्टः त्वं? तर्हि सः वदति, दमनकः आह, न किञ्चित् देवपादानाम् अस्माभिः प्रयोजनं, तेन अहं न आगच्छामि। यदा किञ्चित् सः किञ्चिदेवं दुःखस्वरेण वदति, न किञ्चित् देवपादानाम् अस्माभिः प्रयोजनम्। अरे भवते अस्मत्तः किमपि प्रयोजनं तु नास्ति, देवपादानां भवताम् अस्माकं प्रयोजनमेव नास्ति, तेन अहं न आगच्छामि, तस्तेन कारणेन अहं भवत्पुरतः न आगच्छामि। तथापि राजप्रयोजन विनाशमवलोक्य संदह्यमानहृदयः व्याकुलतया स्वयमेव अभ्यागतः वक्तुम्। इदानीं वदति सः, राजप्रयोजन विनाशम् अवलोक्य, अर्थात् राजप्रयोजनं यद् भवति, अतः राज्ञे यत्किमपि प्रयोजनं भवति इति किमपि अस्ति, तस्य नाशः न भवतु, राज्ञः प्रयोजनकरं यद् भवति तद् भवतु इति कृत्वा राजप्रयोजन विनाशम् अवलोक्य, अर्थात् भवते किमपि प्रयोजनं भवेत् इति अस्ति, तदिदानीं नष्टप्रायः इव दृश्यते। तद् दृष्ट्वा किं? संदह्यमानहृदयः इति वदति। अर्थात् संदह्यमानहृदयः इति हृदये तापम् अनुभवन्, हृदये संदह्यता इति तापम् अनुभवन्, किं? व्याकुलतया इति, व्याकुलतया अतीव दुःखेन अहं स्वयमेव तद् वक्तुम् आगतवान् अस्मि भवत्पुरतः। इदानीं तत् स्वयमेव अहं वक्तुम् आगतवान् अस्मि इति वदति। तर्हि व्याकुलतया स्वयमेव अभ्यागतः वक्तुम् इति सः उक्तवान्। तर्हि एतत् श्रुत्वा तत्र सः किं वदति? इदानीं तस्य कथनमस्ति, एतत् श्रुत्वा सः पश्यतु किं वदति इति। एकं तस्य कृते एकश्लोकमपि वदति। किं वदति सः? प्रियं वा यदि वा द्वेष्यं, शुभं वा यदि वा शुभं,
अपृष्टोपि हितं ब्रूयात् न इच्छेत् पराभवम् इति अस्ति। अरे कीदृशः भवेत्? एवमस्ति, उक्तमस्ति यत् किं, यः प्रियं वा यदि वा द्वेष्यं, प्रियं वा यदि वा द्वेष्यम्, अर्थात् प्रियं वा भवतु अप्रियं वा भवतु, शुभं वा यदि वा अशुभं, शुभं भवतु अन्यथा अशुभं भवतु, परन्तु किं करणीयमस्ति? अपृष्टोपि हितं ब्रूयात् इति अस्ति। अपृष्टोपि नृपेण अपृष्टः चेदपि हितवचनं वदेत्। तत्र नृपस्य पराभवं न इच्छति सः नृपेण अपृष्टः चेदपि, तदेव अस्ति। अपृष्टोपि हितं ब्रूयात्, यस्य नैच्छेत् पराभवं, यस्य राज्ञः पराभवं न इच्छति किं करणीयं भवति? राजा पृच्छति वा न पृच्छति, तस्य समीपं गत्वा हितं वा अहितं वा, शुभं वा अशुभं वा तद् वक्तव्यमेव भवति। राजा पृच्छतु न पृच्छतु, परन्तु वक्तव्यमेव। एषः किञ्चित् मार्गनिर्माणं करोति तत्र, अर्थात् एतस्य उपरि विश्वासस्थापनाय सः किं करोति? किञ्चित् मार्गं स्थापितवान्। इदानीं पश्यतु, भवान् पृष्टवान् चेदपि न पृष्टवान् चेदपि अहं स्वयम् आगत्य वदामि भवत् पुरतः एतत् इति सः किञ्चित् एवं तस्य पुरतः एवम् आगत्य वदति। अथ तस्य तत्र किं साभिप्रायं वचनमाकर्ण्य पिङ्गलकः आह। अरे साभिप्रायम् इत्युक्ते दमनकस्य किञ्चित् विशेषाभिप्रायसहितम्, अर्थात् सः बिट्वीन् दि लैन्स् किमपि स्थापितवान् आसीत् तत्र। भवान् किञ्चित् तस्य किञ्चित् एवं दुःखं, किञ्चित् व्याकुलता इत्यादिकमस्ति, तर्हि साभिप्रायकथनमस्ति। साभिप्रायकथनं जो इत्युक्ते यदा वयं हिंदी भाषायां वदामः कुछ लगाकर बोलना इति, किञ्चित् मनसि किमपि स्थापयित्वा यत् कथयति तस्य साभिप्रायकथनम् इति वदति। तर्हि अत्र किञ्चित् साभिप्रायवचनम् आकर्ण्य पिङ्गलकः आह। किं वक्तुमना भवान्? एषः वक्तुमिच्छति इति इदानीं पिङ्गलः ज्ञातवान्, सिंहः ज्ञातवान्। तर्हि एषः शृगालः दमनकः वदति, दमनकं पृच्छति एतं, किं वक्तुमना भवान्? भवान् किं वक्तुमिच्छति? तत् कथ्यतां यत् कथनीयमस्ति। भवान् यत्किमपि कथयितुम् इच्छति तत् कथयतु, का चिन्ता अस्ति? सः प्राह। दमनकः उक्तवान्, किं देव, सञ्जीवकः युष्मत्पादानाम् उपरि द्रोहबुद्धिरिति विश्वासगतस्य मम विजन इदमाह इति उक्तवान् सः। अर्थात् एवमस्ति, मया परिशीलनमेत, मया किं परिशीलितमस्ति इदानीम्, अर्थात् सञ्जीवकः युष्मत्पादानाम् उपरि, भवतः उपरि द्रोहबुद्धिरिति अहं वक्तुम् इच्छामि। विश्वासगतस्य मम विजन इदमाह इत्युक्ते मम एवमस्ति, विश्वासगतस्य मम, अर्थात् मम एतद् सम्यक् मम विश्वासः अस्ति, तर्हि सः मम विजन इदमाह इत्युक्ते विजने यदा अन्यः कोऽपि नास्ति तस्मिन् अहं सः एकान्ते मां विजन इदमाह इत्युक्ते एकान्ते मां सः एतदुक्तवान्। किमुक्तवान्? विश्वासगतस्य मम विजने इदमाह। किमुक्तवान् सः? कः? सञ्जीवकः मां किमुक्तवान्? युष्मत्पादानाम् उपरि द्रोहबुद्धिरिति अहं ज्ञातवान्। कथं ज्ञातवान्? सः किमुक्तवान् मां? भो दमनक दृष्टा मया, भो दमनक दृष्टा मया, किं दृष्टा मया? अस्य पिङ्गलकस्य सार असारता। असत्यं कथयति सः, पूर्णम् असत्यं कथयति दमनकः। किम् असत्यं कथयति? सः कथयति, पश्यतु, सः माम् उक्तवान्। कः? दमनकः, सञ्जीवकः माम् उक्तवान्। किम् उक्तवान्? अरे दमनकः, दृष्टा मया अस्य पिङ्गलकस्य सार असारता। अरे अहं तस्य सारत्वं, तस्य असारत्वम्, अर्थात् तस्य कुत्र बलमस्ति, कुत्र दुर्बलता अस्ति, एतत् सर्वम् अहं ज्ञातवान्। कः वदति इति वदति? सञ्जीवकः वदति इति वदति, परन्तु असत्यं वदति। तथा सञ्जीवकः न उक्तवान्, परन्तु असत्यं कथयति, अर्थात् तयोः मैत्री भेदार्थम्। तदहम् एनं हत्वा सकलमृगाधिपत्यं त्वत्साचिव्यपदवी समन्वितं करिष्यामि इति। अर्थात् सः किं कथयति?
इदानीं तदहं एनं हत्वा किं सञ्जीवकः कथयति इति वदति किम् इदानीम् अहं पिङ्गलकं हत्वा सकलमृगाधिपत्यं सर्वेषामपि मृगाणां जन्तूनाम् आधिपत्यं स्वीकृत्य त्वस्साजीव्यपदवी समन्वितं करिष्यामि। अर्थात् भवन्तं सचिवरूपेण स्थापयित्वा अहम् अग्रे राज्यं करिष्यामि इति पिङ्गलकम् इति सञ्जीवकः नाम वृषभः उक्तवान् इति दमनकः पिङ्गलकस्य पुरतः असत्यं कथयति, पूर्णमसत्यं कथयति सः। तदहं हत्वा सकलमृगाधिपत्यं त्वस्साजीव्यपदवीं समन्वितं करिष्यामि इति असत्यं कथयति। पिङ्गलकः तु एतत् श्रुत्वा कथमभवत् इति पश्यतु। पिङ्गलकोऽपि तद्वज्रसारप्रहारसदृशदारुणं वचः समाकर्ण्य मोहमुपगतः न किञ्चिदपि उक्तवान् इति। किं जातम्? अरे तस्य अत्यन्तमैत्री अस्ति तेन सह, सञ्जीवकेन सह। तर्हि तस्य यदा वयं जानीमः न अस्माकं मित्रेण किमपि एतादृशं कथितं विपरीतमिति श्रूयते तर्हि कियत् दुःखं भवति। एवमेवं पिङ्गलकस्यापि तद् वज्रसारप्रहारसदृशमिव आसीत्, वज्रायुधेन प्रहारः इव आसीत् तस्य। एतत् श्रुत्वा दारुणमासीत् तादृशवचः, दारुणं वचः समाकर्ण्य श्रुत्वा मोहमुपगतः, अर्थात् मोहालस्यः जातः सः, मोहालस्यः जातः तस्य। इत्युक्ते वज्रायुधेन कृतः प्रहारः इव भयङ्करमासीत् तत्। तत् श्रुत्वा पिङ्गलकः मूर्छां प्राप्तवान्। तर्हि न किञ्चिदपि उक्तवान्। सः किमपि वक्तुमेव सामर्थ्यं नासीत्, तस्य शक्तिः नासीत्। दमनकः बुद्धिमान् अस्ति। दमनकः ज्ञातवान् एतस्य शस्त्रं सम्यक् एव स्थानं प्रति प्रविष्टमस्ति इति। तस्य मुखं दृष्ट्वा एषः ज्ञातवान्, अर्थात् इदानीं कार्यम् अभवत्। दमनकोऽपि तस्य तम् आकारम् आलोक्य, अर्थात् तं भावम् आलोक्य चिन्तितवान्। किं चिन्तितवान्? अयं तावत् सञ्जीवकनिबद्धरागः। एतस्य सिंहस्य इदानीं वस्तुतः कथमस्ति? सञ्जीवकस्य उपरि सः निबद्धरागः अस्ति। निबद्धरागः अस्ति इत्युक्ते महान् अनुरागः अस्ति तस्य उपरि। तन्नूनमनेन मन्त्रिणा राजा विनाशम् अवाप्स्यति इति। अयं तावत् सञ्जीवक निबद्धरागः, तन्नूनम् अनेन मन्त्रिणा राजा विनाशम् अवाप्स्यति इति। अर्थात् किमस्ति? यदा अनेन मन्त्रिणा सञ्जीवकेन निश्चयेन राजा पिङ्गलकः विनाशं प्राप्स्यति इति। इदानीं सः ज्ञातवान् एतस्य मुखं दृष्ट्वा। उक्तं च कथम्? एकं भूमिपति करोति सचिवं राज्ये प्रमाणं यदा तं मोहाच्छ्रयते मद स च मदाद्दास्येन निर्विद्यते। निर्विण्णस्य पदं करोति हृदये तस्य स्वतन्त्रस्पृहः स्वातन्त्र्यस्पृहया ततः स नृपते प्राणेष्वभिद्रुह्यते। एवं लोके अस्ति। एषः ज्ञातवान् यस्यापि उपरि महान् अनुरागः भवति तस्य तु भवति कष्टं राज्ञः। सः चिन्तितवान् एषः निश्चयेन अनेन मन्त्रिणा सञ्जीवकेन विनाशम् अवाप्स्यसि। तस्य कृते सः वदति लोके एवम् उक्तमस्ति। किम् उक्तमस्ति? यद् राजा यदा राज्ये एकं जनं सचिवं प्रमाणभूतम् अधिकारिणं करोति। एकः भूमिपतिः राज्ये प्रमाणं यदा करोति सचिवं, प्रमाणीभूतः इव यं कमपि तत्र राजा सचिवं प्रमाणभूतम् अधिकारिणं करोति, तदा किं भवति? कमपि एवं योजयति सचिवरूपेण। सचिवरूपेण योजयति चेत् तस्य किं भवति? मोहाच्छ्रयते मता। तस्य मोहाद् किं भवति? मोहमुपगतः भवति सः। मोहमुपगतः भवति चेत् तस्य किं भवति? गर्वः प्रविशति, तस्मिन् गर्वः प्रविशति, मदः भवति। स च मदात् दास्येन निर्विद्यते। यदि मदः भवति, अहङ्कारः भवति, तर्हि किं भवति? प्रविष्टगर्वः सः अहं दासः अस्मि इति चिन्तयन् तेन दास्येन खिन्नः भवति। अर्थात्
इदानीं सचिवः अभवत्, ममापि अधिकारः अस्ति, ममापि अधिकारः अस्ति चेत् अहं किमर्थम् एवं दासरूपेण भवामि इति कृत्वा तस्य दास्येन तस्य किं भवति, दास्येन तस्य दुःखं भवति, दास्येन दुःखं भवति इति सः चिन्तयति किम्, अरे अहं किमर्थं दासः इव भवामि, अहमपि अधिकारी भवितुं शक्नोमि इति भवति। तर्हि प्रविष्टगर्वः भवति सः। एवं निर्विण्णस्य पदं करोति हृदये तस्य स्वतन्त्रस्पृहा, सः किं भवति, अरे अहं कियत् कालपर्यन्तम् एवं दासः इति भवामि, निर्विण्णस्य खिन्नस्य तस्य हृदये अहं स्वतन्त्रः भवामि इति इच्छा उत्पन्ना भवति। सर्वेपि चिन्तयन्ति अहं स्वतन्त्रः भवामि, इदानीं मम एतावत् स्थानमस्ति, अधिकारः अस्ति, तर्हि किं भवति, स्वातन्त्र्यस्पृहया ततः स नृपतेः प्राणेष्वपि द्रुह्यति। किं करोति सः, स्वातन्त्र्यस्पृहया ततः स नृपतेः, स्वातन्त्र्यस्पृहया, स्वातन्त्र्यस्पृहया, तस्य इच्छया, तया इच्छया सः राज्ञः प्राणेषु द्रोहम् आचरति। इत्युक्ते सञ्जीवकः अपि तथा द्रोहं कुर्यात्, कस्य उपरि, पिङ्गलकस्य उपरि इति सः चिन्तयति। अतः अत्र किम् उचितम् इति इदानीं सः मनसि एतावत् चिन्तितवान्। एतस्मिन् कालान्तरे पिङ्गलकः इदानीं मूर्छां प्राप्तवान् अस्ति। पिङ्गलकः चेतनां समासाद्य कथमपि तमाह। इदानीम् अस्मिन् सन्दर्भे किम् अस्ति, तत्र पिङ्गलकोऽपि चेतनां समासाद्य कथमपि तमाह। किम्, अरे इदानीं सः किञ्चित् कालपर्यन्तं मोहालस्यम् अभवत्, तस्य मूर्छा प्राप्ता एतावद् श्रुत्वा। इदानीं सः पिङ्गलकः चेतनां समासाद्य कथमपि तमाह। कथञ्चित् तस्य पुरतः एवम् उक्तवान्, सञ्जीवकः तावत् प्राणसमः भृत्यः। अरे भवान् किं कथयति सञ्जीवकस्य विषये, सः तु मम कीदृशमस्ति, प्राणसमः भृत्यः अस्ति। सः कथं मम उपरि द्रोहबुद्धिं करोति, विश्वासः न भवति, पिङ्गलकस्य विश्वासः न भवति। सः वदति, ए भवान् किं कथयति, सः मम प्राणसमः भृत्यः अस्ति, सः मम उपरि द्रोहबुद्धिं करोति इति कथं कथयितुं शक्नोति भवान्। दमनकः देव, भृत्यो भृत्य इति न एकान्तिकमेतत्, उक्तं च न सोऽस्ति पुरुषो राज्ञां यो न कामयते श्रियम् अशक्ता एव सर्वत्र नरेन्द्रं पर्युपासते इति वदति। दमनकः वदति, किं वदति, अरे भवान् वारं वारं दमनकदेव सेवकः इति इत्येतदस्ति खलु, तद् किं नास्ति, एकान्तिकमेतत्, न एकान्तिकमेतत्, एतदेव अन्त्यमिति नास्ति। सेवकः सर्वदा सेवकः इति भवेत् इति नास्ति। सेवकः सर्वदा अन्त्यपर्यन्तं सेवकेनैव भाव्यम् इति एकान्तिकम् इत्युक्ते तस्य अर्थः नियतं नास्ति इत्यर्थः। एतत् अनियतमस्ति। अद्य यः सेवकः भवति, श्वः तु सः यजमानः अपि भवितुमर्हति। सेवकः इति एकः नित्यभावः नास्ति। कदाचित् सः अवसरं प्राप्नोति चेत् अग्रे गच्छति। तदेव वदति देवः, भृत्यो भृत्य इति न एकान्तिकम् एतत्, उक्तं च किं, तत्र वदति न सः अस्ति पुरुषः राज्ञां यो न कामयते श्रियम्। पश्यतु, अत्र यदा सेवकः सेवकत्वे एव तिष्ठति इति नियमः नास्ति। यत् राजानम् आश्रितेषु पुरुषेषु तादृशः कोऽपि नास्ति यः सम्पत्तिं न इच्छति इति। न सोऽस्ति पुरुषो राज्ञां पुरुषे न कोऽपि तादृशः नास्ति यः श्रियं न कामयते इति। सर्वे श्रियम् इच्छन्ति, कः न इच्छति। यदा अस्माकं सर्वत्र यदा अस्माकं कार्यालयाः भवन्ति, तत्रापि यदा अधः कर्मचारिणः भवन्ति, ते अपि मनसि एतद् इच्छन्ति एव, अहमपि एकदिनं तत्र उपरि उपविशामि इति। कः न इच्छति, सर्वे इच्छन्ति। पुनः सेवकः इति आजीवनं कः सेवकत्वं करोति, अशक्ता एव सर्वत्र नरेन्द्रं पर्युपासते। कः सेवककार्यं करोति भो, दुर्बलाः कुर्वन्ति। अशक्ता एव सर्वत्र
नरेन्द्रं पर्युपासते। अशक्ताः दुर्बलाः ते अग्रे गन्तुं न शक्नुवन्ति, ते सर्वकालं नरेन्द्रं पर्युपासते, ते सर्वदा सर्वकालं किं राजानं सेवन्ते। समर्थाः राजानं सेवन्ते चेदपि यदा कदा वा ततः मोक्षं प्राप्य स्वतन्त्राः भवितुम् इच्छन्त्येव इति भावः। तत्र ते कदाचित् गन्तुम् इच्छन्त्येव इति भावः। एतत् श्रुत्वा पिङ्गलकः आह, भद्र, तथापि मम तस्योपरि चित्तवृत्तिः न विकृतिं याति। एष सिंहः वस्तुतः बहु बहु सज्जनः इति न वक्तव्यं, बहु सत्सिंहः। सः इदानीमपि न विश्वसिति। सः वदति किं, भद्र, तथापि मम तस्योपरि चित्तवृत्तिः न विकृतिं याति। मम तस्योपरि इदानीमपि विपरीतं न भासते। अर्थात् इदानीमपि मम सर्वं सत्यमेव चेदपि तस्य सञ्जीवकस्य विषये मम मनसि इदानीमपि विकारः न उत्पद्यते। अथवा साधु इदम् उच्यते। एतत् सर्वं वस्तुतः तत्त्वानि। अत्र यानि ये श्लोकाः भवन्ति ते सर्वे विष्णुशर्मणः यदा तत्र तत्त्वानि, एतत् सर्वम् एकैकमपि एकैकं तत्त्वम्। अत्र पश्यतु, तत्र अनेकदोषदुष्टोऽपि काय कस्य न वल्लभा कुर्वन्नपि वेलीकानि यप्रिय प्रिय एव सः। अरे एवमस्ति, एतत् सत्यमस्ति, परन्तु यदा एवमस्ति अनेकैः दोषैः युक्तमस्ति शरीरं। मम शरीरमस्ति, शरीरे बहवः रोगाः सन्ति, किमपि भवन्ति, तदापि अस्माकं शरीरम् अस्माकं कृते किं न भवति, अनेकदोषदुष्टोऽपि काय कस्य न वल्लभः। अरे कस्य प्रियः न भवति शरीरं? स्वस्य शरीरं स्वस्य कृते प्रियमेव भवति। तत्र भिन्नभिन्नरोगाः भवन्तु, यत्किमपि वा भवतु, कस्य इच्छा न भवति? अनेकदोषदुष्टोऽपि काय कस्य न वल्लभः कुर्वन्नपि वेलीकानि यप्रिय प्रिय एव सः। अरे बहु प्रियता अस्ति यस्य उपरि, सः वेलीकानि दोषान् करोति चेदपि स प्रियः प्रिय एव सः। अर्थात् सः तत्र किमस्ति, सः विरुद्धानि आचरन्नपि प्रियः जनः प्रियः एव भवति इति। तच्छ्रुत्वा दमनकः वदति, दमनकः सम्यक् टैट् करोति, दमनकः सम्यक् स्क्रू चालयति। अत्र पश्यतु, दमनकः, कारण तस्य लक्ष्यमस्ति, तस्य टार्गेट् अस्ति, एतयोः द्वयोः मध्ये कलहः भवेत् इति। सः दमनकः शृगालः, पुनः तेन कारणेन वयं वदामः खलु शृगालबुद्धिः इति। शृगालः बुद्धिमान् इत्यादिकं पञ्चतन्त्रकथाभिः आगता कल्पना। कारणम् अत्रत्य दमनकः पश्यतु कीदृशचटुलः चटुलः अस्ति सः। तेन अन्यथा अन्यथा एतस्य शृगालस्य बुद्धिः शृगालः तावदेव, परन्तु सः चटुलः इति अत्र दमनकः कथयति। किं कथयति दमनकः? तत्र वदति सः, दमनकः इदानीं कथयति, अत एव अयं दोषः, अत एव अयं दोषः। किम् अत एव अयं दोषः इति? किम् एकनिमेषः, अत एव अयं दोषः। अरे भवतः दोषः एषः एव अस्ति। अर्थात् किं वदति तत्र अग्रे सः वदति, यस्मिन्नेवाधिकं चक्षुः आरोपयति पार्थिवः अकुलीन कुलीनो वा स श्रियो भाजनं नरः। अरे एवमस्ति, एतत् प्रियता अस्ति खलु, एतया प्रियतया किं भवति, यस्मिन्नेवाधिकं चक्षुः आरोपयति पार्थिवः। तत्र एवमस्ति, राजा किं करोति, यस्मिन् पुरुषे अधिकां दृष्टिम् आरोपयति। अर्थात् इत्युक्ते स्नेहेन पश्यति। यः राजा भवति सः यस्मिन् पुरुषे बहु स्नेहेन पश्यति, सः अकुलीनः वा भवतु कुलीनः वा भवतु, सः कुलीनः अकुलीनः भवतु कुलीनः वा भवतु, सम्पतः पात्रं भवति। किमर्थम्? अरे सः तु राज्ञः स्वकीयः, राज्ञः स्वकीयः इति अस्ति, राजानम् अपेक्षया अपि तस्य बलम् अधिकं, तस्य बलम् अधिकं, तेन कारणेन सः किं भवति, श्रियं प्राप्नोति तत्र। तदेव वदति अकुलीनः कुलीनः वा सः श्रियः किं भवति, भाजनं भवति,
श्रियो भाचनं नरः। अपरम् इतोपि सः वदति अपरं केन गुणविशेषेण इदानीं सम्यक् इदानीं किञ्चित् प्राप्तवान् सः दमनकः पिङ्गलकम् एकान्ते प्राप्तवान् इदानीं सञ्जीवकः नास्ति तेन सह सम्यक् वदति किं वदति पश्यतु कथं मनःपरिवर्तनं कारयति केन केन गुणविशेषेण स्वामी सञ्जीवकं निर्गुणकमपि निकटे धारयति प्रश्नं पृच्छति सः अरे सः निर्गुणकः किं केन गुणविशेषेण भवान् तं सञ्जीवकं निर्गुणकमपि निकटे स्थारयति अर्थात् सः निर्गुणः तस्मिन् कोऽपि गुणः एव नास्ति तर्हि पुनः भवान् कं गुणविशेषं पश्यति तस्मिन् एवं निकटे स्थापयितुं किमर्थं निकटे धारयति भवान् अथ देव यद्येवं चिन्तयसि यदि भवान् एवं चिन्तयति यदि भवान् एवं चिन्तयति किं किं चिन्तयति चेत् महाकायोऽयम् अरे सः सञ्जीवकः अस्ति खलु वृषभः महाकायः अस्ति इति भवान् चिन्तयति चेत् अरे अनेन रिपून् व्यापादयिष्यामि अहम् एतं स्वीकृत्य एतस्य सहायेन सर्वान् सर्वेषां शत्रूणां हननं करिष्यामि अर्थात् एवम् अहं शत्रून् मारयामि तस्य सहायेन इति भवान् चिन्तयति चेत् एतत्तु लज्जास्पदं तत्तु कदापि न भवति किमर्थं न भवति किमर्थं न भवति इत्युक्ते सः वदति यदा महाकायोऽयम् अनेन रिपून् व्यापादयिष्यामि तस्मात् न सिद्ध्यति तदस्मात् न सिद्ध्यति तदस्मात् न सिद्ध्यति अरे सञ्जीवकेन तत् किमपि कर्तुं न शक्यते किमर्थं यतोऽयं षष्पभोजी अरे सः सस्याहारी अस्ति सः कुत्र गत्वा कं मारयितुं शक्नोति सः तु तृणं भक्षयति सः तृणं भक्षयति षष्पभोजी षष्पभोजी इत्युक्ते तृणाहारी इत्यर्थः सम्पूर्ण वेजिटेरियन् अस्ति सः तर्हि सः गत्वा कं मारयितुं शक्नोति देवपादानां पुनः शत्रवः मांसाशिनः भवतां शत्रवः के भवन्ति भवतां शत्रवः सर्वे नॉन वेजिटेरियन्स् भवतां सर्वे शत्रवः मांसाशिनः ते सर्वे मांसाहारिणः ते बहु किं वदामि बहु शक्तिशालिनः भवन्ति अनन्तरं तेषां स्वभावः भिन्नः भवति तेषां शरीर आकारः भिन्नः भवति एष षष्पभुक् किं करोति तत्र गत्वा इति पश्यति तर्हि तद्रिपुसाधनम् अस्य साहाय्येन न भवति इत्युक्ते अस्य साहाय्येन भवतः शत्रूणां निग्रहणं न सम्भवति तत्तु न भवत्येव तद्रिपुसाधनम् अस्य किं साहाय्येन न भवति निश्चयेन न भवति तस्मादेनं दूषयित्वा हन्यताम् इति अर्थात् इदानीं किमपि अधिकं न चिन्तनीयं किं करणीयं तं दूषयतु कारणं हननात् पूर्वं केनापि प्रकारेण तस्योपरि कश्चन दोषारोपः करणीयः खलु साक्षात् गत्वा कथं मारयति तस्मात् एनं दूषयित्वा किं करणीयं कथमपि दूषयित्वा मारयतु इति वदति पिङ्गलकः एतत् दृष्ट्वा एतत् श्रुत्वा पिङ्गलकस्य महत् दुःखम् आगतम् किं करणीयम् इदानीं सः वदति इदानीं तस्य कष्टं किम् उक्तो भवति यः पूर्वं गुणवानिति संसदि तस्य दोषो न वक्तव्य प्रतिज्ञाभङ्गभीरुणा एतदेव कस्यापि विषये यदा प्रशंसां करोति चेत् विचिन्त्य करणीयमस्ति यदि यस्य कस्यापि समाजस्य पुरतः प्रशंसां कुर्मः तस्य विषये बहु समर्थनं कुर्मः चेत् पुनः तस्य दोषकथनमिति कष्टाय भवति तस्य पुनः दोषारोपः कष्टाय भवति एकवारं भवान् एकवारं किं भवति उक्तः भवति किं यः पूर्वं गुणवान् इति संसदि समाजस्य पुरतः यदि एकवारं किं तर्हि एवं यदि समाजस्य पुरतः एकवारं वदति एषः गुणवान् इति तस्य दोषो न वक्तव्यः पुनः प्रतिज्ञाभङ्गभीरुणा तस्य दोषः न वक्तव्यः प्रतिज्ञाभङ्गभीरुणा कारणं प्रतिज्ञाभङ्गः भवति एवं करोति चेत् तर्हि तस्य भयं भवति एतद् वक्तुं तर्हि इदानीं कथम् अहं करिष्यामि उक्तो भवति यः पूर्वं गुणवान् इति संसदि दमनक सञ्जीवकस्य विषये पिङ्गलकः बहु उक्तवान् एषः योग्यः परमयोग्यः एषः तादृशः ईदृशः इत्यादि
भिन्न भिन्न प्रकारेण तस्य प्रशंसां कृतवान् गुणवान् इति इदानीं कथं तस्य दोषारोपणं कर्तुं शक्यते इति चेत् इति वदति। अन्यच्च तस्य धर्मसङ्कटमस्ति। मया अस्य तव वचनेन अभयप्रदानं दत्तम्। अरे भवानेव तत्र कारणम्। एतस्य अभयप्रदानं केन दत्तं? मया दत्तं। कथं दत्तवान्? भवतः अभिप्रायम् अनुसृत्य। दमनकः एव आनीय पिङ्गळक सञ्जीवकयोः परिचयं कारितवान् न? दमनकः एव आनीय द्वयोः परिचयं कारितवान्। अरे अहं तस्य अभयं भवतः वचनानुसारम् अहं दत्तं। तत् कथं स्वयमेव व्यापादयामि? इदानीं तत् स्वयम् अहं कथं तद् नाशयामि? स्वयं कथम् अहं तस्य उल्लङ्घनं करोमि? तद् अहमेव स्वयं कथं तद् मारयामि तम् इति तस्य कथम् अहं यदा अभयं दत्तवान् अहं तस्मै तम् अहं स्वयं अहं तस्य मारणं कथं करोमि? यथा अभयं दत्तवान् सः एव स्वयं मारयति इति योग्यं भवति वा? सर्वदा सञ्जीवकः अयं सुहृत् अस्माकम्। अरे सञ्जीवकः मम मित्रमस्ति, न तं प्रति कश्चित् मन्युः अस्ति। तस्य उपरि सः मम सुहृत् अस्ति, मम तस्य उपरि मन्युः कोऽपि नास्ति। मन्युः नाम कोपः। मम तस्य उपरि कोऽपि कोपः नास्ति, कश्चित् मन्युरस्ति। उक्तं च किम् उक्तमस्ति? तत्र एवमस्ति, इतः सदैत्यप्राप्तः श्रीर् नेत एवार्हदीक्षयं विषवृक्षोऽपि संवर्ध्य स्वयं चेतुमसाम्प्रतम् इति। तत्र कथं वदति? तत्र इतः स दैत्यप्राप्तः श्रीः न इत एवार्हदीक्षयम् इति वदति सः। अरे पश्यतु कथमस्ति इत्युक्ते, यत् सः दैत्यः तारकासुरः इतः एव सम्पदं प्राप्तवान् अस्ति, तस्य इतः एव विनाशनं न उचितम् इति कुत्र अस्ति? कालिदासः वदति। तत्र शिवः तत्र तस्मै वरं ददाति, तारकासुराय। किं वरं ददाति? भवन्तः जानन्ति कुमारसम्भवस्य कथा। तदेव अत्र वदति। किम्? इतः स दैत्यप्राप्तः श्रीर् न इत एवार्हदीक्षयम्। शिवः वरं दत्तवान्, महेश्वरः। यदि शिवः महेश्वरः वरं दत्तवान् तर्हि सः वदति इदानीं तं मारयितुम् अहं न शक्नोमि। किमर्थम्? अहमेव तस्मै वरं दत्तवान्। तस्य कृते एकम् उपमापि कालिदासः तत्र वदति। कुमारसम्भवस्य पद्यमस्ति एतत्। कुमारसम्भवस्य पद्यमस्ति एतत्। इतः सदैत्यप्राप्तः श्रीर् न इत एवार्हदीक्षयम् विषवृक्षोऽपि संवर्ध्य स्वयं चेतुमसाम्प्रतम्। वैयाकरणसिद्धान्तकौमुद्याः कारकप्रकरणे एतदस्ति। यदा कर्मप्रवचनीयसंज्ञासन्दर्भे विषवृक्षोऽपि संवर्ध्य स्वयं छेतुमसाम्प्रतम् इति उदाहरणं तत्र दत्तमस्ति। विषवृक्षः अस्ति, परन्तु अहं स्वयं स्थापितवान्, अहं स्वयम् आरोपितवान्, जलसेचनं कृतवान्। एतत् सर्वं कृत्वा विषवृक्षः उन्नतः जातः। तदा ज्ञातम् एषः विषवृक्षः अस्ति इति। परन्तु तत् स्वयं तस्य कर्तनं कर्तुं किञ्चित् मनसि दुःखं भवत्येव। तत् कर्तुं न शक्यते। कारणं मम हस्तेन जलसेचनं कृतं, मम हस्तेन आरोपितं, मम हस्तेन तस्य रक्षणं कृतम्। इदानीं तं कर्तयितुं कष्टमेव भवति इति। तदेव विषवृक्षोऽपि संवर्ध्य स्वयं चेतुम् असाम्प्रतं। तद् योग्यं नास्ति। अर्थात् स्वेनैव प्रवर्धितः वृक्षः तस्य स्वयमेव छेदनं न उचितमिति इति वदति। तर्हि तत्र वदति पुनः, अग्रेपि वदति सः, पिङ्गळकस्य दुःखमेव। पिङ्गळकः किञ्चित् इदानीं बहु कष्टे आपतितः, किं करणीयम् इति सः न जानाति। तर्हि सः वदति पुनरपि, आदौ न वा प्रणयिनां प्रणयो विधेयो दत्तोऽथवा प्रतिदिनं परिपोषणीय उत्क्षिप्य यक्षिपति तत्प्रकरोति लज्जां भूमौ स्थितस्य पतनात् भयमेव नास्ति इति वदति। आदौ न वा प्रणयिनां प्रणयो विधेयो। अरे पश्यतु, इदानीं सः किञ्चित् तत्त्वं वदति। किं तत्त्वं वदति? अरे एवमस्ति, प्रियजनानां विषये प्रेम एव न करणीयम् इति वदति सः। किमस्ति? आदौ न वा प्रणयिना प्रणयो विधेयः। कदापि कुत्रापि प्रणयः न विधेयः। किमर्थम्? एवं कष्टं भवति अन्ततो गत्वा किमपि विपरीतं भवति चेत्। आदौ न वा प्रणयिनां
प्रणयो विधेयो प्रियजनानां विषये प्रेम एव न करणीयम्। किमर्थं? पुनः किं करणीयं भवति? दत्तोऽथवा प्रतिदिनं परिपोषणीयः। यदि प्रेम क्रियते चेत् प्रतिदिनं तस्य परिपोषणं करणीयं भवति। प्रतिदिनं तस्य परिपोषणं करणीयं भवति। उक्षिप्य यक्षिपति तत् प्रकरोति लज्जाम्। उक्षिप्य यक्षिपति, वयं बहुत चढ़ाकर नीचे गिराना इति वदति, तदेव वस्तुतः उक्षिप्य यक्षिपति तत् प्रकरोति लज्जाम्। यमपि एवं प्रेम्णा उपरि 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 नीत्वा एकदिनम् उपरि नीत्वा टपे इति अधः पातनं, तत् करोति लज्जाम्। तद् लज्जा विषयः। अर्थात् कमपि एवम् उपरि नीत्वा ततः पातनम् इति वस्तुतः लज्जास्पदम्। भूमौ स्थितस्य पतनात् भयमेव नास्ति। यदि कमपि उपरि नयति, भूमौ यः तिष्ठति तस्य पतनभयं न भवति, यः उपरि गच्छति तस्य पतनभयम् अधिकं भवति। तस्मात् प्रेम न करणीयम् इति इदानीं पिङ्गलकस्य चिन्तनं, तत्त्वचिन्ता तस्य। उपकारिषु यः साधु साधुत्वे तस्य को गुणः, अपकारिषु यः साधु स साधु सद्भिरुच्यते। साधु लक्षणं वदति। कः नाम साधु? उपकारिषु यः साधु साधुत्वे तस्य को गुणः। अर्थात् एवमस्ति, अस्माकं तत्र पूर्वश्लोकस्य आशयः स्नेहेन यस्य उपरि तस्य प्रत्युपकारकरणेन साधुत्वं प्रदर्श्यते, न स्नेहेन यस्य उपरि नयनं न क्रियते तस्य पतनं स्नेहच्युतिः वा भवेत् इति भयमेव नास्ति। यः अस्माकम् उपकारं करोति, उपकारिषु यः साधु, यः अस्माकम् उपकारं करोति, तत्र उपकारं करोति तस्य प्रत्युपकारकरणेन साधुत्वं प्रदर्श्यते चेत् तत्र कः गुणः अस्ति? अरे कस्य कृतेपि मया उपकारः कृतः, सः प्रत्युपकाररूपेण किमपि करोति, तत्र कः गुणः अस्ति? तत्तु स्वाभाविकं, गिव एंड टेक पॉलिसी। यदा कृतं तस्य फलं तावदेव। अपकारिषु यः साधु स साधु सद्भिरुच्यते। यः अपकारं करोति तस्यापि प्रत्युपकारकरणे यः भवति सः तद् वस्तुतः साधुत्वं भवति। यः उपकारं कृतवान् तस्य प्रत्युपकारं करोति इति साधुत्वं नास्ति। यः अपकारं करोति तस्य प्रत्युपकारं करोति इति वस्तुतः साधुत्वं, तदेव सद्भिरुच्यते। सः साधु सद्भिरुच्यते। पश्यतु, उपकारिषु यः साधु साधुत्वे तस्य को गुणः, अपकारिषु यः साधु साधु स साधु सद्भिरुच्यते इति उक्तम्। तदुक्त्वा एतत् सर्वं पिङ्गलकस्य मनोगतं ज्ञात्वा इदानीं सः अन्तिमं वदति, तद् द्रोहबुद्धेरपि मया अस्य न विरुद्धम् आचरणीयम्। अरे पश्यतु, सः द्रोहबुद्धिः स्यात् मम उपरि, सः मम उपरि द्रोहबुद्धिः स्यात्, तथापि मया तस्योपरि विरुद्धं न आचरणीयम् इति पिङ्गलकः कथयति। इति मया अस्य विरुद्धं न। एतत् श्रुत्वा इतोपि दमनकः वदति, किं स्वामिन् नैष राजधर्मो यद्रोहबुद्धिरपि क्षम्यते। एषः राजधर्मः नास्ति, एषः राजधर्मः नास्ति। किं? यः द्रोहबुद्धिः उपरि भवति, राज्ञः उपरि यस्य द्रोहबुद्धिः अस्ति तस्य उपरि तस्य क्षमा तत् योग्यं नास्ति। अर्थात् भवते द्रुह्यते तस्यापि क्षमा क्रियते भवान्। सः एषः राजधर्मः न, एषः राजधर्मः न। किमर्थं? तुल्यार्थं तुल्यसामर्थ्यं मर्मज्ञं व्यवसायिनम् अर्धराज्यहरं भृत्यं यो न हन्या स हन्यते। अरे राज्ञा एवं करणीयं। कथं? तुल्यार्थं तुल्यसामर्थ्यं मर्मज्ञं व्यवसायिनम् अर्धराज्यहरं भृत्यं यो न हन्या स हन्यते। एवमस्ति। राजधर्मः कः? पश्यतु, एतत् सर्वं राजधर्मं शिक्षयितुं विष्णुशर्मा कथयति। सः वदति, यस्य समीपे समाना सम्पत्तिः अस्ति, तुल्यार्थं,
यस्य समानं बलमस्ति तुल्यसामर्थ्यम् अनन्तरं यः मर्मज्ञः भवति रहस्यं जानाति अनन्तरं यः व्यवसायी अस्ति उद्योगशीलः अस्ति अनन्तरम् अस्ति यश्च राजतुल्यतया अर्धराज्यं हर्तुमपि समर्थः अस्ति तं यदि राजा न हन्ति अर्धराज्यहरं भृत्यं यो न हन्यते अन्यात् स हन्यते तर्हि स राजा स्वयमेव राजानं हन्ति इत्युक्ते भवान् आत्महत्यां करोति इति अवगच्छतु अर्थात् यः अर्धराज्यहरं भृत्यं यो न हन्यात् सः स्वयमेव हन्यते अरे तस्य मरणं तु भवति एव स्वयमेव हन्यते इत्युक्ते सः आत्महत्यां करोति इति अर्थः अपरम् इतोपि वदति सः किं वदति त्वया अस्य सखित्वात् सर्वोऽपि राजधर्मः परित्यक्तः इदानीं भवतः महान् दोषः कः अरे तेन सह मैत्रीं स्थापयित्वा सखित्वात् सर्वोऽपि राजधर्मः परित्यक्तः इदानीं भवान् सर्वमपि राजधर्मं परित्यक्तवान् राजधर्माभावात् सर्वोऽपि विरक्तिं गतः अरे भवान् राजधर्मं न करोति इति कृत्वा सर्वे प्रजाः इदानीं विरक्तिं गताः सन्ति इत्युक्ते तत्र किमस्ति अर्थात् राजधर्मः गतः राजधर्मः न राजधर्मः पालनं राजधर्मः तन्न भवति तेन भवतां विषये इदानीं सर्वेपि मृगाः विरक्तिम् आपन्नाः सन्ति यः सञ्जीवकः सः शष्पभोजी सः तु तृणाहारी सञ्जीवकः तु तृणाहारी सः सस्याहारी अस्ति भवान् मांसादः भवान् तु नॉन वेजिटेरियन् अस्ति भवान् मांसादः भवान् मांसभुक् अस्ति तव प्रकृतयश्च भवतः प्रजाः अपि तादृशाः ते सर्वे सम्यक् नॉन वेजिटेरियन् भोजनम् इच्छन्ति भवतः मित्रं तु सस्याहारी अस्ति तेन किं जातं तद् इदानीं किं जातं तत् तव अवन्ध्य व्यवसाय बाह्यं कुतस्तासां मांसाशनम् अरे तत् तव अवन्ध्य व्यवसाय बाह्यं कुतस्तासां मांसाशनम् इदानीं किं जातम् इत्युक्ते सः तृणभक्षकः अस्ति खलु भवतः अमोघ प्रयत्नेन विना अवन्ध्य व्यवसाय बाह्यम् इति अर्थात् भवतः बहु प्रयत्नः करणीयः भवतः अत्यन्त महत्वपूर्ण प्रयत्नेन विना तासां प्रजानां मांसभोजनं कथं प्राप्यते मांसभोजनं कथं भवति कुतः तासां मांसाशनं तद्रहिताः ताः त्वां त्यक्त्वा यास्यन्ति अरे इदानीं तद् न ददाति भवान् तर्हि भवन्तं त्यक्त्वा इदानीं किं भवति ते अन्यत्र गच्छेयुः ततोपि त्वं विनष्ट एव इति इत्युक्ते भवान् इदानीं किं भवति ततोपि त्वं विनष्ट एव इत्युक्ते ततः अपि भवान् विनष्टः एव भविष्यति इदानीं प्रजानां सकाशात् सम्यक् चलति तस्य सम्यक् चलति अस्य संगत्या पुनः ते न कदाचित् आखेटके मतिर्भविष्यति किं जातमिति इदानीम् अस्य सञ्जीवकस्य सहवासेन भवतः पुनः कदापि आखेटके मतिर्भविष्यति भवते आखेटके इत्युक्ते मृगयायां यदा अन्य जन्तूनां मारणे मृगयायां मनः एव न भविष्यति कथं तस्य कृतेपि सः एकं वदति कथं भवति उक्तं च किम् उक्तमस्ति यादृशैः सेव्यते भृत्यैः यादृशांश्चोपसेवते कदाचिन्नात्र सन्देहः तादृक् भवति पूरुषः अरे एवमस्ति यादृशैः सेव्यते अरे एवमस्ति यद् राजानं यादृशाः सेवकाः सेवन्ते राजा च यादृशानां सेवकानां सहवासे तिष्ठति सोऽपि तादृशः एव भवति यादृशैः सेव्यते भृत्यैः यादृशश्च उपसेवते ये जनाः कीदृशाः तत्र राज्ञः सेवां कुर्वन्ति सहवासेन राजापि तादृशः भवति इति विषये कदाचिन्नात्र सन्देहः अस्मिन् विषये सन्देहः एव नास्ति अस्मिन् विषये सन्देहः एव नास्ति तादृक् भवति पुरुषः अरे पुरुषः तादृशः भवति अर्थात् यत्र एवमस्ति यः राजानं यादृशाः सेवन्ते राजा च यादृशानां सेवकानां सहवासे तिष्ठति
सोऽपि तादृशः एव भवति राजा, अत्र सन्देहः नास्ति इति कथयति। तदनन्तरम् अग्रे कथयति, कथमस्ति इति वदति। तत्र एवं भवति सहवासस्य विषये। सहवासेन किं भवति? सहवासस्य विषये एकं श्लोकं श्रावयति। किम्? संदत्तायसि संस्थितस्य पयसो नामापि न ज्ञायते, मुक्ताकारतया तदेव नलिनी पत्रस्थितं राजते, स्वादौ सागरशुक्तिकुक्षिपतितं तज्जायते मौक्तिकं, प्रायेणाथम मध्यमोत्तम गुण संवासतो जायते। सहवासेन उत्तमः अपि भवति केचन, कश्चन मध्यमः अपि भवति, कश्चन अधमः अपि भवति। कथं? पश्यतु, लोहः संदप्तः अस्ति। संदप्तायसि संस्थितस्य पयसः, यदा अयसः, कीदृशः अयसः? अत्युष्णे अयसि पतितस्य जलस्य जलकणस्य नामापि यथा न ज्ञायते। अर्थात् तत् कुत्र गतमिति न ज्ञायते। एकः जलकणः, लोहः अस्ति, उष्णः, तत्र पतितः क्षणाभ्यन्तरे तत् नष्टं भवति, तस्य पुनः दर्शनमेव न भवति। परन्तु अपरं नलिनीपत्रं, कमलपत्रं, तत्र एकं जलकणं पतति चेत् किं भवति? तद् मुक्तिका इव शोभते। मुक्ताकारतया तदेव नलिनी पत्रस्थितं राजते। नलिनीपत्रस्थितं तदेव जलकणं पत्रस्थितं भवति चेत् मुक्ताकारतया राजते। स्वादौ सागरमुक्तिशुक्तिकुक्षिपतितं तज्जायते मौक्तिकं। स्वादिनक्षत्रे सागरशुक्ति भवति, शुक्तिका भवति सागरे, तस्य उपरि शुक्तिकुक्षिपतितं, स्वादिनक्षत्रे सागरशुक्तिकुक्षिपतितं जलकणं तज्जायते मौक्तिकं, मौक्तिकं रूपेण परिवर्तते। प्रायेण सहवासेन अधमः अपि भवति, मध्यमः भवति, उत्तमगुणः अपि संवासतो जायते इति वदति। तथा च अग्रे वदति किम्? असतां संगदोषेण साधवो यान्ति विक्रियां, दुर्योधन प्रसंगेन भीष्मो गोहरणे गतः। पश्यतु कथमस्ति? असतां संगदोषेण, अरे यदा एवमस्ति, असतां संगदोषेण, यदा असताम् इत्युक्ते दुष्टानां सहवासदोषेण सत्पुरुषाः अपि विकारं प्राप्नुवन्ति। असतां संगदोषेण साधवो यान्ति विक्रियां। दुष्टानां सहवासेन किं भवति? साधूनामपि विक्रियता भवति, इत्युक्ते विकारं प्राप्नुवन्ति। पश्यतु भीष्मः कियान् उत्तमः अस्ति, परन्तु दुर्योधनप्रसङ्गेन, महाभारतस्य सन्दर्भं, दुर्योधनस्य सहवासेन गोहरणार्थं गतः भीष्मः। विराडराजा तस्य समीपं तत्र राज्ये गोहरणाय भीष्मः गतवान्। किमर्थं गोहरणाय गन्तव्यम् आपतितं? दुर्योधनस्य सहवासेन विराडराजस्य समीपं गोहरणार्थं भीष्मः गतः। एवं सहवासदोषः भवति। अत एव सन्तः नीचसङ्गं वर्जयन्ति। तेन किं? सज्जनैः किं करणीयं भवति? नीचसङ्गं परित्यक्तव्यं भवति। इत्युक्ते केनापि नीचसङ्गः न करणीयः, नीचैः सह सहवासः न करणीयः। नीचैः सह सहवासेन कदाचित् एवं करणीयं भवति। न ह्यविज्ञातशीलस्य प्रदातव्यप्रतिश्रयः, मत्गुणस्य च दोषेण हता मन्दविसर्पिणी इति एककथायाः अपरस्याः कथायाः तत्र एक सूत्रं तत्र अस्ति। किमस्ति? तेन कारणेन उच्यते, किम् उच्यते? तत्र उक्तमस्ति यत् यस्य स्वभावः सम्यक् न ज्ञातः, न हि अविज्ञातशीलस्य प्रतिश्रयः प्रदातव्यः। अविज्ञातशीलस्य प्रतिश्रयः न प्रदातव्यः। अरे यस्य स्वभावं सम्यक् न जानाति तस्य कृते आश्रयः कदापि न दातव्यः। प्रथमं परिशीलनीयम्, एतस्य स्वभावः कीदृशः।
अन्यथा कष्टं भवति। कीदृशं कष्टं भवति तत्र वदति मत्कुणस्य च दोषेण किं जातं हता मन्दविसर्पिणी मक्कुणस्य दोषेण मृदा इव भवति इति वदति। मन्दविसर्पिणी मक्कुणस्य दोषेण मृदा इव भवति तथा भवति इति। मन्दविसर्पिणी इति काचित् केनचित् मत्कुणेन मत्कुणस्य सहवासेन मत्कुणाय आश्रयं दत्तवती इति कृत्वा स्वयं मृता स्वयं हता इति तत्र वाक्यस्य अर्थः। एककथायाः सूत्रमस्ति तत्। तर्हि सः पृच्छति, अरे पिङ्गलकः आह कथमेतत् एतत् किमस्ति एतत् भवान् किम् उक्तवान् मत्कुणस्य च दोषेण हता मन्दविसर्पिणी इति। तर्हि सः वदति कथमेतत् सः अब्रवीत् दमनकः उक्तवान् तदेव अद्य अहं मम सन्देशे स्थापितवान् मन्दविसर्पिणी मक्कुणकथा इति। मन्दविसर्पिणी मत्कुणकथा इति। तत्र किञ्चित् कथायाः आरम्भं कुर्मः वयम्। अस्ति कस्यचित् महीपतेः कस्मिंश्चित् स्थाने मनोरमं शयनस्थानम्। एकस्मिन् राज्ये कश्चन राजा महीपति आसीत्। तस्य कुत्रचित् मनोरमं शयनस्थानं तस्य शयनगृहम् अत्यन्तं सुन्दरं मनोहरम् एकं शयनस्थानम् अस्ति। कस्य राज्ञः महीपति अस्ति तस्य उत्तमं स्थानमस्ति मनोरमं सुन्दरं स्थानं। तत्र शुक्लतर पट युगल मध्य संस्थिता मन्दविसर्पिणी नाम श्वेता यूका प्रतिवसति स्म। तस्य राज्ञः मनोहरं शुक्लतर पटयुगल मध्य संस्थिता। तत्र यथेष्टम् आच्छादकानि भवन्ति राजशयनागारे। तत्र शुक्लतर पटयुगलमस्ति। शुक्लवर्णस्य वस्त्रद्वयं सम्यक् अस्ति। पटद्वयं शुक्लवर्णस्य तत्र तत्र अत्यन्तं श्वेतवर्णयुतस्य वस्त्रद्वयस्य मध्ये मन्दविसर्पिणी नाम श्वेता यूका वासं करोति स्म। मन्दविसर्पिणी नाम श्वेता यूका। यूका इत्युक्ते यद् शिरसि भवति तद् लैस् इति वदति इंग्लिश भाषायां। लैस् इति हेड् लैस् इति तत्र एकः प्राणिविशेषः तद् तत्र कण्डूयनं करोति। सामान्यं लघुबालकानां बालिकानाम् इत्यादीनां भवति। एतत् ज्येष्ठानामपि भवति कदाचित्। एवं केवलं बालकानां वयः दृष्ट्वा आगच्छति इति नास्ति। तद् सर्वेषां भवति। यूका इत्युच्यते लैस्। तर्हि एषा तस्य यूकायाः नाम अस्ति मन्दविसर्पिणी इति यूकायाः नाम। सा श्वेतवर्णा आसीत्। श्वेतवर्णा मन्दविसर्पिणी अस्ति। श्वेतवर्णा सा सम्यक् तत्र निवासं करोति स्म। कुत्र? शुक्लतर पटयुगल मध्य संस्थिता। तत्र राज्ञः तत्र एवमस्ति। तत्र वस्त्रद्वयं तत्र वासं करोति स्म। श्वेतायूका प्रतिवसति स्म। सा च तस्य महीपतेः रक्तम् आस्वादयन्ती सुखेन कालं नयमाना तिष्ठति। राज्ञः रक्तं सम्यक् प्राप्नोति। सा राजा यदा निद्रां करोति आगत्य सम्यक् रक्तं पिबति। एवं सुखेन तस्याः निवासः भवति स्म मन्दविसर्पिण्याः। अन्ये दृष्ट्वा सः तत्र शयने कश्चित् ब्राह्म्यन् अग्निमुखो नाम मत्कुणः समायातः। अपरस्मिन् दिने अन्येद्युः तत्र शयने किमस्ति? तत्र शयने कः आगतवान्? सः एकः मत्कुणः आगतः। मत्कुणो नाम मत्कुणः अपि एकः प्राणिविशेषः। बग् इति वदति इंग्लिश भाषायां BUG। यदा वस्त्रेषु शय्यायाम् इत्यादिकं भवति। सिनेमा थियेटर् मध्ये अधिकं भवति। तत्र एतद् पुरातनकालस्य सिनेमा थियेटर् मध्ये तद् अधिकं भवति। तत्र बग् इत्युच्यते, मक्कुणः इत्युच्यते। तत्र सः किमुक्तवान्? तत्र अन्येद्युः तत्र शयने क्वचित् कुत्रचित् कुतः आगतवान् इति न ज्ञायते। कुतश्चित् किम् एकः मत्कुणः तत्र तस्य नाम अस्ति अग्निमुखः। युगायाः नाम अस्ति मन्दविसर्पिणी। मत्कुणस्य नाम अस्ति अग्निमुखः। तर्हि तस्य नाम अग्निमुखः। अग्निमुखो नाम कश्चन मत्कुणः तत्र समायातः। कुत्र? एतस्य राज्ञः गृहम् आगतवान्। तर्हि
अथ तं दृष्ट्वा सा विषण्णवदना प्रोवाच। इदानीम् एतं दृष्ट्वा इदानीं सा तु तत्र महाराणी इव निवासं करोति स्म, अन्य कोऽपि प्राणिः नास्ति तत्र, महाराणी अस्ति तत्र, महाराजा शयनं करोति, तस्य सम्यक् रक्तपानेन एषा तत्र जीवति स्म। इदानीं नवीनः कश्चन आगतः इति कृत्वा सा किञ्चित् विषण्णा जाता, विषण्णवदना अभवत्। विषण्णा भूत्वा सा उक्तवती, भो अग्निमुख, कुतस्त्वम् अत्र अनुचितस्थाने समायातः? अरे भवान् किमर्थम् अत्र, एतत् भवतः स्थानं नास्ति, भवान् एतस्मिन् अनुचिते स्थाने किमर्थम् आगतवान्? तावत् तद्यावन्न कश्चित् पश्यति तावत् शीघ्रं गम्यताम्। इदानीम् अन्यः कोऽपि यावत्पर्यन्तं न पश्यति शीघ्रमेव भवान् इतः प्रस्थास्यताम्। इदानीम् अधिककालम् अत्र न स्थातव्यम् इति अस्ति इति सः उक्तवान्। तर्हि इदानीं तत्र समायातः इति सः इदानीं पृष्टवान्, भवान् कोऽपि अपरः यावत्पर्यन्तम् आगच्छति तावत्पर्यन्तं भवान् इदानीं शीघ्रमेव इतः प्रस्थानं करोतु इति सः उक्तवती। तावत् शीघ्रं गम्यताम् इति, शीघ्रमेव भवान् इतः गच्छतु इति सा उक्तवती। एतत् श्रुत्वा सः किं वदति, तस्य किं कथनमस्ति, मत्कुणः कथं मन्दविसर्पिणीं मोहयति इति वयम् अग्रिमे रविवासरे एतस्याः कथायाः अपरं भागं पश्यामः। इदानीम् एतावत् उक्त्वा वयम् अत्र अद्यतनकथां वयम् अत्र तिष्ठामः। मधुकर। धन्यवादः महोदयः। अद्यतना अपि कथा बहु उत्तमा आसीत्। तथापि वस्तुतः एकं गत रविवासरे अहम् एकां प्रार्थनां सर्वेभ्यः कृतवान्। तदनुसारम् अद्य अनेकानि मुखानि अत्र दृश्यन्ते। तथापि इतोपि मम प्रार्थना अस्ति यत् अन्येपि कृपया वर्गे वीडियो उद्घाट्य यदि उपविशन्ति चेत् सर्वेषां परिचयः भवेत्, अस्माकं परिवारः वर्धेत इति मे कामना वर्तते। वस्तुतः वर्गस्य आरम्भे एव मम मनसि आसीत्, परन्तु वर्गस्य आरम्भे अल्पाः एव जनाः आसन्। अस्तु,